ॐ अस्य श्री बटुकभैरव ब्रह्म कवच तांत्रिक भैरव ऋषिः अनुष्टुप् छन्दः श्री बटुकभैरवो देवता श्री बटुकभैरव प्रसाद सिद्ध्यर्थे जपे विनियोगः। ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके बटुकाय पातु नाभौ चापुदुद्धरणाय च पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहु युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः। ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा। ॐ ह्रीं पादो महाकाल पातु वीसारसोर्दे। ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः। गणराट् पातु जिह्वायाम् अष्टाभिः शक्तिभिः सह। ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा। ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः। ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका। असिताङ्गशरः पातु ललाटं रुद्रभैरवः। ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः। उन्मत्तभैरवः पातु हृदयं मम सर्वदा। ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः। संहारभैरवः पातु मूलाधारं च सर्वदा। ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं। हंसबीजं पातु हृदे सोऽहं रक्षतु पादयोः। ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे जजा रक्षद्वारमूले च दशदिक्षु समन्ततः। ॐ ह्रीं प्रणमं पातु सर्वाङ्गं लज्जबीजं महाभये। इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं। यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं सदानन्दमयो भूत्वा लभते परमं पदं। य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात्। जलमध्येऽग्निमध्ये वा दुर्गे हे शत्रुसङ्कटे कवचस्मरणात् देवी सर्वत्र विजयी भवेत्। भक्तियुक्तेन मनसा कवचं यदि देद्यति कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः। तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः। यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः। यः कवचम् अज्ञात्वा यो जपेत् बटुकं नरः न चाप्नोति तस्य परं नरकामवाप्नुयात्। मन्वन्तरत्रयं स्थित्वा तिर्यज्ञो न जायते इहलोके महारोगी दारिद्र्येणातिपीडितः। शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः। देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कर्पण्यरहितायालं बटुकभक्तिरताय च। यो परागे प्रदाता वै तस्य स्यात् सत्वरम्। आयुर्विद्यायशो धर्मं बलं चैव न संशयः। इति ते कृतं देवी गोपिनीयं स्वयो निवद। बटुकभैरव ब्रह्मकवचम्। ॐ अस्य श्री बटुकभैरव ब्रह्म कवच तांत्रिक भैरव ऋषिः अनुष्टुप् छन्दः श्री बटुकभैरवो देवता श्री बटुकभैरव प्रसाद सिद्ध्यर्थे जपे विनियोगः। ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके
बटुकाय पातु नाभौ चापदुद्धरणाय च पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहु युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादो महाकाल पातु विसारसोर्दे ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका असिताङ्गशरः पातु ललाटं रुद्रभैरवः ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः उन्मत्तभैरवः पातु हृदयं मम सर्वदा ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः संहारभैरवः पातु मूलाधारं च सर्वदा ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं हंसबीजं पातु हृदे सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे च रक्षद्वारमूले च दशदिक्षु समन्ततः ॐ ह्रीं प्रणमं पातु सर्वाङ्गं लज्जबीजं महाभये इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं सदानन्दमयो भूत्वा लभते परमं पदं य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात् जलमध्येऽग्निमध्ये वा दुर्गे हे शत्रुसङ्कटे कवचस्मरणात् देवी सर्वत्र विजयी भवेत् भक्तियुक्तेन मनसा कवचं यदि देद्यति कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्नोति तस्य परं नरकामवाप्नुयात् मन्वन्तरत्रयं स्थित्वा तिर्यज्ञो न जायते इहलोके महारोगी दारिद्र्येणातिपीडितः शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कर्पण्यरहितायालं बटुकभक्तिरताय च यो परागे प्रदाता वै तस्य स्याति सत्वरम् आयुर्विद्यायशो धर्मं बलं चैव न संशयः इति ते कृतं देवी गोपिनीयं स्वयोनिवद बटुकभैरवब्रह्मकवचम् ॐ अस्य श्रीबटुकभैरवब्रह्मकवच तान्त्रिकभैरवऋषिः अनुष्टुप्छन्दः श्रीबटुकभैरवो देवता श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके बटुकाय पातु नाभौ चापदुद्धरणाय च पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहु युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा
ॐ ह्रीं पादो महाकाल पातु वीसारसोर्दे ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका असिताङ्गशरः पातु ललाटं रुद्रभैरवः ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः उन्मत्तभैरवः पातु हृदयं मम सर्वदा ॐ ह्रीं नाभिदेशे कपाली च इङ्गे भीषणभैरवः संहारभैरवः पातु मूलाधारं च सर्वदा ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं हंसबीजं पातु हृदे सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे जजा रक्षद्वारमूले च दशदिक्षु समन्ततः ॐ ह्रीं प्रणमं पातु सर्वाङ्गं लज्जबीजं महाभये इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं सदानन्दमयो भूत्वा लभते परमं पदं य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात् जलमध्ये वा दुर्गे हे शत्रुसङ्कटे कवचस्मरणात् देवी सर्वत्र विजयी भवेत् भक्तियुक्तेन मनसा कवचं यदि देद्यति कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्लोलिफलं तस्य परं नरकामवाप्नुयात् मन्वन्तरत्रयं स्थित्वा तिर्युग्यो न जायते इहलोके महारोगी दारिद्र्येणातिपीडितः शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कर्पण्यरहितायालं बटुकभक्तिरताय च यो परागे प्रदाता वै तस्य स्यात् सत्वरम् आयुर्विद्यायशो धर्मं बलं चैव न संशयः इति ते कृतं देवी गोपिनीयं स्वयोनिवद बटुकभैरवब्रह्मकवचम् ॐ अस्य श्रीबटुकभैरवब्रह्मकवच तान्त्रिकभैरवऋषिः अनुष्टुप्छन्दः श्रीबटुकभैरवो देवता श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके बटुकाय पातु नाभौ चापुदुद्धरणाय च पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहु युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादो महाकाल पातु वीसारसोर्दे ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा ॐ ह्रीं विश्वनाथ सदा पातु
सर्वाङ्गं मम सर्वदः। ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका। असिताङ्गशरः पातु ललाटं रुद्रभैरवः। ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः। उन्मत्तभैरवः पातु हृदयं मम सर्वदा। ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः। संहारभैरवः पातु मूलाधारं च सर्वदा। ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं। हंसबीजं पातु हृदे सोऽहं रक्षतु पादयोः। ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे च रक्षद्वारमूले च दशदिक्षु समन्ततः। ॐ ह्रीं प्रणमं पातु सर्वाङ्गं लज्जबीजं महाभये। इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं। यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं। सदानन्दमयो भूत्वा लभते परमं पदं। य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं। कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात्। जलमध्येऽग्निमध्ये वा दुर्गे हे शत्रुसङ्कटे। कवचस्मरणात् देवी सर्वत्र विजयी भवेत्। भक्तियुक्तेन मनसा कवचं यदिदेद्यति। कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः। तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं। तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः। यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः। यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्नोति तस्य परं नरकामवाप्नुयात्। मन्वन्तरत्रयं स्थित्वा तिर्युग्यो न जायते। इहलोके महारोगी दारिद्र्येणातिपीडितः। शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः। देयं पुत्राय शिष्याय शान्ताय प्रियवादिने। कर्पण्यरहितायालं बटुकभक्तिरताय च। यो परागे प्रदाता वै तस्य स्याति सत्वरम्। आयुर्विद्यायशो धर्मं बलं चैव न संशयः। इति ते कृतं देवी गोपिनीयं स्वयोनिवद। बटुकभैरवब्रह्मकवचम्। ॐ अस्य श्रीबटुकभैरवब्रह्मकवच तान्त्रिकभैरवऋषिः। अनुष्टुप्छन्दः। श्रीबटुकभैरवो देवता। श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके। बटुकाय पातु नाभौ चापदुद्धरणाय च। पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च। सर्वदा पातु ह्रीं बीजं बाहु युगलमेव च। षडङ्गसहितो देवो नित्यं रक्षतु भैरवः। ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा। ॐ ह्रीं पादो महाकाल पातु वीसारसोर्दे। ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः। गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह। ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा। ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः। ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका। असिताङ्गशरः पातु ललाटं रुद्रभैरवः। ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः। उन्मत्तभैरवः पातु हृदयं मम सर्वदा।
ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः संहारभैरवः पातु मूलाधारं च सर्वदा ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं हंसबीजं पातु हृदि सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे च रक्षद्वारमूले च दशदिक्षु समन्ततः ॐ ह्रीं प्रणमं पातु सर्वाङ्गं लज्जबीजं महाभये इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं सदानन्दमयो भूत्वा लभते परमं पदं य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात् जलमध्ये अग्निमध्ये वा दुर्गे हे शत्रुसङ्कटे कवचस्मरणात् देवी सर्वत्र विजयी भवेत् भक्तियुक्तेन मनसा कवचं यदि देद्यति कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्नोति तस्य परं नरकामवाप्नुयात् मन्वन्तरत्रयं स्थित्वा तिर्युग्यो न जायते इह लोके महारोगी दारिद्र्येणातिपीडितः शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कर्पण्यरहितायालं बटुकभक्तिरताय च यो परागे प्रदाता वै तस्य स्याति सत्वरम् आयुर्विद्यायशो धर्मं बलं चैव न संशयः इति ते कृतं देवी गोपिनीयं स्वयोन्निवद बटुकभैरवब्रह्मकवचम् ॐ अस्य श्रीबटुकभैरवब्रह्मकवच तान्त्रिकभैरवऋषिः अनुष्टुप्छन्दः श्रीबटुकभैरवो देवता श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके बटुकाय पातु नाभौ चापदुद्धरणाय च पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहु युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादो महाकाल पातु वीसारसोर्दे ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका असिताङ्गशरः पातु ललाटं रुद्रभैरवः ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः उन्मत्तभैरवः पातु हृदयं मम सर्वदा ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः संहारभैरवः पातु मूलाधारं च सर्वदा ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं हंसबीजं पातु हृदि सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानोस्समानं च
उदानं व्यनधे च रक्षद्वारमूले च दशदिक्षु समन्ततः ॐ ह्रीं प्रणमं पातु सर्वाङ्गं लज्जबीजं महाभये इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं सदानन्दमयो भूत्वा लभते परमं पदं य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात् जलमध्ये वा दुर्गे हे शत्रुसङ्कटे कवचस्मरणात् देवी सर्वत्र विजयी भवेत् भक्तियुक्तेन मनसा कवचं यदि देद्यति कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्नोति तस्य परं नरकामवाप्नुयात् मन्वन्तरत्रयं स्थित्वा तिर्युग्यो न जायते इह लोके महारोगी दारिद्र्येणातिपीडितः शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कर्पण्यरहितायालं बटुकभक्तिरताय च यो परागे प्रदाता वै तस्य स्याति सत्वरम् आयुर्विद्यायशो धर्मं बलं चैव न संशयः इति ते कृतं देवी गोपिनीयं स्वयोन्निवद बटुकभैरवब्रह्मकवचम् ॐ अस्य श्रीबटुकभैरवब्रह्मकवच तान्त्रिकभैरवऋषिः अनुष्टुप्छन्दः श्रीबटुकभैरवो देवता श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके बटुकाय पातु नाभौ चापदुद्धरणाय च पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहु युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादो महाकाल पातु वीसारसोर्दे ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका असिताङ्गशरः पातु ललाटं रुद्रभैरवः ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः उन्मत्तभैरवः पातु हृदयं मम सर्वदा ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः संहारभैरवः पातु मूलाधारं च सर्वदा ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं हंसबीजं पातु हृदे सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे च रक्षद्वारमूले च दशदिक्षु समन्ततः ॐ ह्रीं प्रणमं पातु सर्वाङ्गं लज्जबीजं महाभये इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं
सदानन्दमयो भूत्वा लभते परमं पदं य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात् जलमध्ये वा दुर्गे हे शत्रुसङ्कटे कवचस्मरणात् देवी सर्वत्र विजयी भवेत् भक्तियुक्तेन मनसा कवचं यदि देद्यति कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्नोति तस्य परं नरकामवाप्नुयात् मन्वन्तरत्रयं स्थित्वा तिर्युग्यो न जायते इहलोके महारोगी दारिद्र्येणातिपीडितः शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कर्पण्यरहितायालं बटुकभक्तिरताय च यो परागे प्रदाता वै तस्य स्याति सत्वरम् आयुर्विद्यायशो धर्मं बलं चैव न संशयः इति ते कृतं देवी गोपिनीयं स्वयो निवद बटुकभैरवब्रह्मकवचम् ॐ श्री बटुकभैरवब्रह्मकवच तान्त्रिकभैरवऋषिः अनुष्टुप्छन्दः श्रीबटुकभैरवो देवता श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके बटुकाय पातु नाभौ चापदुद्धरणाय च पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहु युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादो महाकाल पातु वीसारसोर्दे ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका असिताङ्गशरः पातु ललाटं रुद्रभैरवः ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः उन्मत्तभैरवः पातु हृदयं मम सर्वदा ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः संहारभैरवः पातु मूलाधारं च सर्वदा ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं हंसबीजं पातु हृदे सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे जजा रक्षद्वारमूले च दशदिक्षु समन्ततः ॐ ह्रीं प्रणमं पातु सर्वाङ्गं लज्जबीजं महाभये इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं सदानन्दमयो भूत्वा लभते परमं पदं य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात् जलमध्ये वा दुर्गे हे शत्रुसङ्कटे कवचस्मरणात् देवी सर्वत्र विजयी भवेत् भक्तियुक्तेन मनसा कवचं यदि देद्यति
कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्लोलिफलं तस्य परं नरकामवाप्नुयात् मन्वन्तरत्रयं स्थित्वा तिर्यज्ञो न जायते इह लोके महारोगी दारिद्र्येणातिपीडितः शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कर्पण्यरहितायालं बटुकभक्तिरताय च यो परागे प्रदाता वै तस्य स्याति सत्वरम् आयुर्विद्यायशो धर्मं बलं चैव न संशयः इति ते गदितं देवी गोपिनीयं स्वयो निवद बटुकभैरवब्रह्मकवचम् ॐ अस्य श्रीबटुकभैरवब्रह्मकवच तान्त्रिकभैरवऋषिः अनुष्टुप्छन्दः श्रीबटुकभैरवो देवता श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके बटुकाय पातु नाभौ चापदुद्धरणाय च पुरद्वयं लिङ्गमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहु युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादो महाकाल पातु वीसारसोर्दे ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका असिताङ्गशरः पातु ललाटं रुद्रभैरवः ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः उन्मत्तभैरवः पातु हृदयं मम सर्वदा ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः संहारभैरवः पातु मूलाधारं च सर्वदा ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं हंसबीजं पातु हृदे सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे जजा रक्षद्वारमूले च दशदिक्षु समन्ततः ॐ ह्रीं प्रणमं पातु सर्वाङ्गं लज्जबीजं महाभये इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं सदानन्दमयो भूत्वा लभते परमं पदं य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात् जलमध्ये वा दुर्गे हे शत्रुसङ्कटे कवचस्मरणात् देवी सर्वत्र विजयी भवेत् भक्तियुक्तेन मनसा कवचं यदिदेद्यति कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्लोलिफलं तस्य
परं नरकामवाप्नुयात् मन्वन्तरत्रयं स्थित्वा तिर्युग्यो निषजायते इहलोके महारोगी दारिद्र्येणातिपीडितः शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कर्पण्यरहितायालं बटुकभक्तिरताय च यो परागे प्रदाता वै तस्य स्याति सत्वरम् आयुर्विद्यायशो धर्मं बलं चैव न संशयः इति ते कृतं देवी गोपिनीयं स्वयो निवद बटुकभैरवब्रह्मकवचम् ॐ अस्य श्री बटुकभैरवब्रह्मकवच तान्त्रिकभैरवऋषिः अनुष्टुप् छन्दः श्रीबटुकभैरवो देवता श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके बटुकाय पातु नाभौ चापदुद्धरणाय च पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहु युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादो महाकाल पातु वीसारसोर्दे ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका असिताङ्गशरः पातु ललाटं रुद्रभैरवः ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः उन्मत्तभैरवः पातु हृदयं मम सर्वदा ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः संहारभैरवः पातु मूलाधारं च सर्वदा ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं हंसबीजं पातु हृदे सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे जजा रक्षद्वारमूले च दशदिक्षु समन्ततः ॐ ह्रीं प्रणमं पातु सर्वाङ्गं लज्जबीजं महाभये इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं सदानन्दमयो भूत्वा लभते परमं पदं य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात् जलमध्ये वा दुर्गे हे शत्रुसङ्कटे कवचस्मरणात् देवी सर्वत्र विजयी भवेत् भक्तियुक्तेन मनसा कवचं यदिदेद्यति कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः तस्य पादाम्बुजद्वन्द्वं राज्ञां मुकुटभूषणं तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्नोति तस्य परं नरकामवाप्नुयात् मन्वन्तरत्रयं स्थित्वा तिर्युग्यो निषजायते इहलोके महारोगी दारिद्र्येणातिपीडितः शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कर्पण्यरहितायालं बटुकभक्तिरताय च
योपरागे प्रदाता वै तस्य स्याति सत्वरम् आयुर्विद्यायशोधर्मं बलं चैव न संशयः इति ते कृतं देवी गोपिनीयं स्वयो निवद बटुकभैरवब्रह्मकवचम् ॐ अस्य श्रीबटुकभैरवब्रह्मकवच तान्त्रिकभैरवऋषिः अनुष्टुप्छन्दः श्रीबटुकभैरवो देवता श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके बटुकाय पातु नाभौ चापुदुद्धरणाय च पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहु युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादो महाकाल पातु विसारसोर्दे ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका असिताङ्गशरः पातु ललाटं रुद्रभैरवः ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः उन्मत्तभैरवः पातु हृदयं मम सर्वदा ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः संहारभैरवः पातु मूलाधारं च सर्वदा ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं हंसबीजं पातु हृदे सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे जजा रक्षद्वारमूले च दशदिक्षु समन्ततः ॐ ह्रीं प्रणमं पातु सर्वाङ्गं लज्जबीजं महाभये इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं सदानन्दमयो भूत्वा लभते परमं पदं य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात् जलमध्ये वा दुर्गे हे शत्रुसङ्कटे कवचस्मरणात् देवी सर्वत्र विजयी भवेत् भक्तियुक्तेन मनसा कवचं यदिदेद्यति कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्लोलिफलं तस्य परं नरकामवाप्नुयात् मन्वन्तरत्रयं स्थित्वा तिर्यज्ञो न जायते इह लोके महारोगी दारिद्र्येणातिपीडितः शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कर्पण्यरहितायालं बटुकभक्तिरताय च योपरागे प्रदाता वै तस्य स्याति सत्वरम् आयुर्विद्यायशोधर्मं बलं चैव न संशयः इति ते कृतं देवी गोपिनीयं स्वयो निवद बटुकभैरवब्रह्मकवचम् ॐ अस्य श्रीबटुकभैरवब्रह्मकवच तान्त्रिकभैरवऋषिः अनुष्टुप्छन्दः
श्रीबटुकभैरवो देवता श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके बटुकाय पातु नाभौ चापुदुद्धरणाय च पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहु युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः। ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा। ॐ ह्रीं पादो महाकाल पातु विसारसोर्दे। ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः। गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह। ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा। ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः। ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका। असिताङ्गशरः पातु ललाटं रुद्रभैरवः। ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः। उन्मत्तभैरवः पातु हृदयं मम सर्वदा। ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः। संहारभैरवः पातु मूलाधारं च सर्वदा। ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं। हंसबीजं पातु हृदे सोऽहं रक्षतु पादयोः। ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे च रक्षद्वारमूले च दशदिक्षु समन्ततः। ॐ ह्रीं प्रणमं पातु सर्वाङ्गं लज्जबीजं महाभये। इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं। यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं। सदानन्दमयो भूत्वा लभते परमं पदं। य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं। कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात्। जलमध्येऽग्निमध्ये वा दुर्गे हे शत्रुसङ्कटे। कवचस्मरणात् देवी सर्वत्र विजयी भवेत्। भक्तियुक्तेन मनसा कवचं यदिदेद्यति। कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः। तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं। तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः। यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः। यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्नोति तस्य परं नरकामवाप्नुयात्। मन्वन्तरत्रयं स्थित्वा तिर्यज्ञो न जायते। इहलोके महारोगी दारिद्र्येणातिपीडितः। शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः। देयं पुत्राय शिष्याय शान्ताय प्रियवादिने। कर्पण्यरहितायालं बटुकभक्तिरताय च। यो परागे प्रदाता वै तस्य स्यात् सत्वरम्। आयुर्विद्यायशो धर्मं बलं चैव न संशयः। इति ते कृतं देवी गोपिनीयं स्वयोनिवद। बटुकभैरवब्रह्मकवचम्। ॐ अस्य श्रीबटुकभैरवब्रह्मकवच तान्त्रिकभैरवऋषिः। अनुष्टुप्छन्दः। श्रीबटुकभैरवो देवता श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके बटुकाय पातु नाभौ चापुदुद्धरणाय च पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च
सर्वदा पातु ह्रीं बीजं बाहुयुगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादो महाकाल पातु विसारसोर्दे ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका असिताङ्गशरः पातु ललाटं रुद्रभैरवः ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः उन्मत्तभैरवः पातु हृदयं मम सर्वदा ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः संहारभैरवः पातु मूलाधारं च सर्वदा ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं हंसबीजं पातु हृदे सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे च रक्षद्वारमूले च दशदिक्षु समन्ततः ॐ ह्रीं प्रणमं पातु सर्वाङ्गं लज्जबीजं महाभये इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं सदानन्दमयो भूत्वा लभते परमं पदं य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात् जलमध्येऽग्निमध्ये वा दुर्गे हे शत्रुसङ्कटे कवचस्मरणात् देवी सर्वत्र विजयी भवेत् भक्तियुक्तेन मनसा कवचं यदिदेद्यति कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्लोलिफलं तस्य परं नरकामवाप्नुयात् मन्वन्तरत्रयं स्थित्वा तिर्यज्ञो न जायते इह लोके महारोगी दारिद्र्येणातिपीडितः शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कर्पण्यरहितायालं बटुकभक्तिरताय च यो परागे प्रदाता वै तस्य स्याति सत्वरम् आयुर्विद्यायशो धर्मं बलं चैव न संशयः इति ते कृतं देवी गोपिनीयं स्वयोनिवद बटुकभैरवब्रह्मकवचम् ॐ अस्य श्रीबटुकभैरवब्रह्मकवच तान्त्रिकभैरवऋषिः अनुष्टुप्छन्दः श्रीबटुकभैरवो देवता श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके बटुकाय पातु नाभौ चापुदुद्धरणाय च पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहुयुगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादो महाकाल पातु विसारसोर्दे ॐ ह्रीं कालशरः पातु
कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका असिताङ्गशरः पातु ललाटं रुद्रभैरवः ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः उन्मत्तभैरवः पातु हृदयं मम सर्वदा ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः संहारभैरवः पातु मूलाधारं च सर्वदा ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं हंसबीजं पातु हृदि सोऽहं रक्षतु पादयोः ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे च रक्षद्वारमूले च दशदिक्षु समन्ततः ॐ ह्रीं प्रणवं पातु सर्वाङ्गं लज्जबीजं महाभये इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं सदानन्दमयो भूत्वा लभते परमं पदं य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात् जलमध्ये वा दुर्गे हे शत्रुसङ्कटे कवचस्मरणात् देवी सर्वत्र विजयी भवेत् भक्तियुक्तेन मनसा कवचं यदि देद्यति कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्लोलिफलं तस्य परं नरकामवाप्नुयात् मन्वन्तरत्रयं स्थित्वा तिर्युग्यो न जायते इहलोके महारोगी दारिद्र्येणातिपीडितः शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कर्पण्यरहितायालं बटुकभक्तिरताय च यो परागे प्रदाता वै तस्य स्यात् सत्वरम् आयुर्विद्यायशो धर्मं बलं चैव न संशयः इति ते कृतं देवी गोपिनीयं स्वयोनिवद बटुकभैरवब्रह्मकवचम् ॐ अस्य श्रीबटुकभैरवब्रह्मकवच तान्त्रिकभैरवऋषिः अनुष्टुप्छन्दः श्रीबटुकभैरवो देवता श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके बटुकाय पातु नाभौ चापुदुद्धरणाय च पुरद्वजं लिङ्गमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाहुयुगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ह्रीं पादो महाकाल पातु वीसारसोर्दे ॐ ह्रीं कालशरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायाम् अष्टाभिशक्तिभिः सह ॐ ह्रीं दण्डपाणिर्गुह्ये मूले भैरवी सहिस्तथा ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका
असिताङ्गशरः पातु ललाटं रुद्रभैरवः। ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः। उन्मत्तभैरवः पातु हृदयं मम सर्वदा। ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः। संहारभैरवः पातु मूलाधारं च सर्वदा। ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलम्। हंसबीजं पातु हृदि सोऽहं रक्षतु पादयोः। ॐ ह्रीं प्राणापानोस्समानं च उदानं व्यनधे च रक्षद्वारमूले च दशदिक्षु समन्ततः। ॐ ह्रीं प्रणवं पातु सर्वाङ्गं लज्जबीजं महाभये। इति श्रीब्रह्मकवचं भैरवस्य प्रकृतितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं। यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमं। सदानन्दमयो भूत्वा लभते परमं पदं। य इदं कवचं देवी चिन्तयेन्मन्मुखोद्यतं। कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात्। जलमध्येऽग्निमध्ये वा दुर्गे हे शत्रुसङ्कटे। कवचस्मरणात् देवी सर्वत्र विजयी भवेत्। भक्तियुक्तेन मनसा कवचं यदि वेद्यति। कामतुल्यस्तदा नारीणां रिपूणां च यमोपमः। तस्य पादाम्बुजद्वन्द्वं राज्यां मुकुटभूषणं। तस्य भूतिं विलोक्यस्य कुबेरोऽपि तिरस्कृतः। यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः। यः कवचम् अज्ञात्वा यो जपेद्बटुकं नरः न चाप्नोति तस्य परं नरकामवाप्नुयात्। मन्वन्तरत्रयं स्थित्वा तिर्युग्यो न जायते। इहलोके महारोगी दारिद्र्येणातिपीडितः। शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः। देयं पुत्राय शिष्याय शान्ताय प्रियवादिने। कर्पण्यरहितायालं बटुकभक्तिरताय च। यो परागे प्रदाता वै तस्य स्यात् सत्वरम्। आयुर्विद्यायशो धर्मं बलं चैव न संशयः। इति ते कृतं देवी गोपिनीयं स्वयोनिवद। बटुकभैरवब्रह्मकवचम्।